इदानीमहं प्रौढमनोरमायाः कारकप्रकरणम् अधिकृत्य या शाब्दबोधप्रक्रिया प्रचलन्ती विद्यते तां प्रक्रियाम् अग्रे सारयामि। मूले यथा प्रतिपादितं विद्यते वैयाकरणानां नये धात्वर्थमुख्यविशेष्यकः शाब्दबोधः भवति। नैयायिकानां नये प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः भवति। पुनश्च एकः मुख्यः विषयः अत्र वर्तते। आख्यातस्थले तिङन्तस्थले पचति गच्छति पठति इत्यादिषु प्रकृतिप्रत्ययौ साहार्थं ब्रूतः तत्र प्रत्ययार्थस्य प्राधान्यम् अयं यः औत्सर्गिकः नियमः सनियमः वैयाकरणैः त्यज्यते। तत्र वचनद्वयं प्रमाणत्वेन वर्तते। अन्याः युक्तयः अपि वैयाकरणैः प्रदर्शिताः। एकं वचनं भाष्यकारस्य क्रियाप्रधानम् आख्यातम् इति वाक्यद्वयं सूत्रद्वये भगवता भाष्यकारेण उक्तं। भवद्भिः ज्ञायते एव भुवादयो धातवः इति सूत्रं, रूपकसूत्रं, पुनश्च ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यत्रापि वाक्यमिदं वस्तुतः रूपकसूत्रे ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रद्वये उक्तमस्ति। यास्कवचनमपि तत्र प्रमाणं भावप्रधानम् आख्यातं सत्त्वप्रधानानि नामानि। अतः आख्यातस्थले तिङन्तस्थले भावस्य धात्वर्थस्य प्राधान्यम् अङ्गीक्रियते, प्रत्ययार्थस्य प्राधान्यं नाङ्गीक्रियते। इदानीं वैयाकरणैः यदा खण्डनं क्रियते तदा न केवलं प्रथमान्तार्थमुख्यविशेष्यकस्य शाब्दबोधस्य खण्डनम् अपितु आख्यातस्थले प्रत्ययार्थ मुख्यविशेष्यक शाब्दबोधस्यापि सहैव खण्डनं वर्तते। गतदिने अस्माभिः वाक्यं दत्तं पश्य मृगो धावति। अस्मात् वाक्यात् नैयायिकानां मते कीदृशः बोधः भवति, वैयाकरणानां मते कीदृशः बोधः भवति। किञ्च यदि आख्यातस्थले प्रत्ययार्थस्य प्राधान्यम् अङ्गीक्रियते तदा किं दूषणम्। एतत् सर्वं सामान्यतः मया गतदिने प्रोक्तं। पुनरेकवारम् अहं वदामि, यतोहि अन्ते इदं वाक्यम् आगतं। तत्र नैयायिकानां नये पश्य मृगो धावति इति वाक्यात् बोधः कथं भवति। तदा उच्यते मृगः धावति महावाक्यस्य खण्डवाक्यं। पूर्वं मृगो धावति इत्यस्य कः अर्थः, पश्य इत्यस्य कः अर्थः, पुनः उभयोः सम्बन्धः कथं भवति। न्यायमते पूर्वं प्रतिपाद्यते। न्यायमते धातोः फले व्यापारे च शक्तिः, ति प्रत्ययेन कृतिः कर्तृत्वं वर्तमानकालः एकत्वं प्रतिपाद्यते। वस्तुतः ईदृशे स्थले एकत्वप्रतिपादनस्य आवश्यकता नास्ति न्यायमते इति दिनद्वयात् प्राक् अस्माभिः प्रतिपादितं। कथमन्वयः तत्र उच्यते। धावति इत्यत्र धात्वर्थः धावनानुकूलः व्यापारः। वस्तुतः धावनानुकूलव्यापारः संयोगानुकूलव्यापारविशेष एव। यतोहि धावनानुकूलः व्यापारः धात्वर्थः इति उच्यते तदा फलस्य सुस्पष्टतया प्रतीतिर्न जायते। अतः संयोगानुकूलव्यापारः इति उच्यताम्। अर्थात् अत्र धात्वर्थः संयोगरूपं फलं पुनः पदचलनादि व्यापारः, इमौ द्वौ अत्र धात्वर्थौ वर्तेते। ति प्रत्यार्थः कृतिः वर्तमानकालः, इमौ द्वौ अर्थौ वर्तेते। एकत्वं यः अर्थः वर्तते तस्य न्यायमते आवश्यकता न भवति। इदानीं धात्वर्थः संयोगरूपः फलम् अनुकूलत्वसम्बन्धेन धात्वर्थे व्यापारे अन्वेति। पुनः धावधात्वर्थः व्यापारः ति प्रत्यार्थे कृतौ अनुकूलत्वसम्बन्धेन अन्वेति। ति प्रत्यार्थः वर्तमानकालः कर्तृप्रत्ययस्थले न्यायमते कृतौ अन्वेति। एवञ्च वर्तमानकालिकी कृतिः पुनः ति प्रत्यार्थस्य कृतेः समवायसम्बन्धेन प्रथमान्तार्थे मृगपदार्थे अन्वयः। मृगपदोत्तरा या सुविभक्तिः तया विभक्त्या एकत्वं प्रतिपाद्यते। तच्च एकत्वं विशेषणतया प्रकृत्यर्थे मृगे अन्वेति।
एवंच मृगो धावति इति खंडवाक्यात् न्यायमतेः बोधः भवति संयोगानुकूल व्यापारानुकूल वर्तमानकालिक कृत्याश्रयः एकत्व विशिष्टः मृगः। पुनः पश्य इति पदं वर्तते, लोट लकारः मध्यम पुरुषः इति ज्ञायतेव। इदानीं यत्र यत्र प्रायेण टीकासु वैयाकरणैः पश्य इत्यस्य न्यायदिशा अर्थविवरणं कृतं वर्तते मान्यैः टीकाकृतभिः पंडिततल्लजैः, तदहं पूर्वं वदामि। यथा गच्छति इत्यत्र ति प्रत्यार्थः तिङर्थः कृतिः, पश्य इत्यत्रापि सि प्रत्यार्थः लोडर्थः कृतिः वर्तमानकालः, इमौ द्वौ अर्थौ अंगीकृतौ वर्तेते। दृश्यधात्वर्थः ज्ञानानुकूलः व्यापारः, दर्शनानुकूल व्यापारः इति सामान्येन सर्वैः भणितं वर्तते। किन्तु दर्शनानुकूल व्यापारः इत्युच्यमाने बोधः न भवति। यतो हि दृश्यधातोः यथा चाक्षुष प्रत्यक्षे प्रयोगः भवति तथैव ज्ञान सामान्येपि प्रयोगः भवति। ईदृशे स्थले टीकाकाराः किं कुर्वन्ति, यत् किमपि उक्त्वा यत्र बन्धनं न भवेत् तथा कृत्वा ते अग्रे सरन्ति। वस्तुतः अवश्यं वाच्यं जानाति इत्यत्र यथा ज्ञान सामान्यं प्रतीयते, पश्य इत्यत्र धातुना ज्ञान सामान्यस्य प्रतीतिर्न भवति, अपितु दृश्यधात्वर्थः अत्र चाक्षुष प्रत्यक्षम्। पुनः व्यापारः अस्ति न वा इति नैयायिकानां किं मतं गतदिने मया प्रतिपादितं। किन्तु तन्मतं मत्वा अस्माभिः वैयाकरणैः यद् विवरणं कृतं तेन भाति दृश्यधात्वर्थः चाक्षुष प्रत्यक्षम् अथ च तदनुकूलः व्यापारः इंद्रिय सन्निकर्ष रूपः व्यापारः भवेत्, नेत्रो उन्मिलनादि रूपः व्यापारः भवेत्, किन्तु व्यापारः अंगीकृतः टीकाकृतिभिः। पुनः ति प्रत्यार्थः कृतिः, तत्र सि प्रत्यार्थः कृतिः लोडर्थः कृतिः, पुनश्च लोडर्थः प्रेरणा विधिः इत्यपि अंगीक्रियते। तत्र विधिः कथमस्ति, विधेः किं स्वरूपं न्यायमतेपि बहुधा उक्तम्, इष्ट साधनत्वं कृति साध्यत्वं तत्र अहं न गच्छामि। शब्द शक्ति प्रकाशिकाकार मते विधि पदार्थः कः अन्यदेव मतं तत्र मिलति। सामान्येन अस्माभिः उच्यते अत्र लोडर्थः प्रेरणा। लोडर्थः प्रेरणा यथा वैयाकरणानां मते धात्वर्थे अन्वेति तद्वत् न्यायमतेपि धात्वर्थे अन्वयः क्रियताम्, तत्रैव क्रियते। एवंच पश्य इत्यत्र दृश्यधात्वर्थः चाक्षुष प्रत्यक्षम् इति फलम्, तदनुकूलः व्यापारः वर्तते नेत्रोन्मिलन व्यापारः, इंद्रिय सन्निकर्ष रूपः व्यापारो वा तस्मिन् व्यापारे लौकिक विषयताशाली चाक्षुष प्रत्यक्षस्य फलस्य अनुकूलत्व संबंधेन अन्वयः क्रियताम्। पुनः व्यापारस्य अनुकूलत्व संबंधेन कृतौ अन्वयः क्रियताम्। कृतेश्च पुनः आश्रयता संबंधेन पश्य इति पदेन अध्याहृतं त्वम् इति पदम्। तत्र युष्मदर्थः यः कर्ता वर्तते प्रथमान्तार्थः, तस्मिन् प्रथमान्तार्थे युष्मदर्थे तत्र लोडर्थः कृतिः समवायेन अन्वेति, लोडर्थः प्रेरणा व्यापारे अन्वेति। आहत्य पश्य इत्यस्मात् बोधः जायते। कः बोधः? पश्यन्तु, प्रेरणा विषयीभूतः लौकिक विषयताशाली प्रत्यक्षानुकूलः यः व्यापारः तदनुकूला या कृतिः तदाश्रयः त्वम् इति प्रथमान्तार्थ मुख्य विशेषकः शाब्दबोधः जायते। यद्यपि एवं प्रकारेण वर्णनं टीकाकृतिभिः नैव कृतं प्रायेण, तैस्तु सामान्येन एवं उक्तं दर्शनानुकूल कृत्याश्रयः त्वं, तेन इदं न भाति धात्वर्थः कः प्रत्यार्थः कः कस्य कुत्रान्वयः इति नैव भाति। अतः यथा मया अवगतं तथा प्रतिपादितम्। एवञ्च इदानीं खण्ड वाक्यबोधानन्तरं सम्पूर्णस्य वाक्यस्य कीदृशः अर्थबोधः पुनः प्रतिपादनीयः। मृगो धावति इत्यस्मात् नैयायिकानां मते बोधः संजातः संयोगानुकूल व्यापारानुकूल वर्तमानकालिक कृत्याश्रयः मृगः। पश्य इत्यनेन बोधः जातः प्रेरणा विषयीभूत चाक्षुष प्रत्यक्षानुकूल व्यापारानुकूल कृत्याश्रयः त्वं कृतिमान त्वं इति बोधः जातः।
इदानीं पश्य इत्यत्र कर्माकाङ्क्षा वर्तते। पश्य किं पश्य इत्याकाङ्क्षायां खण्डवाक्येन खण्डवाक्ये विद्यमानैः पदैः उपस्थापिताः अनेके पदार्थाः सन्ति। तेषु विद्यमानेषु पदार्थेषु कस्यचित् पदार्थस्य पश्य इत्यत्र कर्मत्वेन अन्वयः इदानीं वाच्यः। पश्यतु तत्र धावनस्य संयोगानुकूल व्यापार रूपस्य धात्वर्थस्य कर्मत्वेन पश्य इत्यत्र दर्शनक्रियायां नैयायिकैः अन्वयः वक्तुं न शक्यते। कुतः? धावनं धात्वर्थः इदानीम् एकत्र प्रकारतया अन्वितः। यद्यपि तत्र तत्र टीकायां लिखितं मृगपदार्थे धावनं प्रकारतया अन्वितं, वस्तुतः साक्षात् मृगे न्यायमते नैव अन्वेति, अपितु धात्वर्थः प्रकारतया ती प्रत्यार्थे कृतौ अन्वितः। कृतिस्तावत् प्रकारतया प्रथमान्तार्थे मृग पदार्थे अन्वेतीति स्थितिर्वर्तते। किंतु भवेन्ना मृग पदार्थे कृति रूपे अर्थे वा यदि धावन रूपः धात्वर्थः प्रकारतया अन्वितः तर्हि तस्य धात्वर्थस्य पुनः पश्य इत्यत्र प्रकारतया कर्मत्वेन अन्वयः कर्तुं न शक्यते। यतः नियमः अयं वर्तते एकत्र विशेषणत्वेन प्रकारत्वेन अन्वितस्य अपरत्र अर्थे विशेषणता न भवति इति कस्य नियमः वर्तते। एवञ्च इदानीं धात्वर्थस्य धावनस्य प्रकारत्वं कर्मत्वेन अन्वयः पश्य इत्यत्र भवता वक्तुमेव न शक्यते। अतः खण्डवाक्येन उपस्थापितः न्यायदिशा प्रधानीभूतः यस्तावत् प्रथमान्तार्थः मृगः तस्य मृगस्य इदानीं कर्मत्वेन अस्माभिः दृशिक्रियायां दर्शनक्रियायाम् अन्वयः वाच्यः। यदा मृगपदार्थस्य दृशिक्रियायां कर्मत्वेन अन्वयः क्रियते तदा मृगपदार्थे कर्मत्वम् आगतं, तच्च कर्मत्वम् अनुक्तं वर्तते। कुतः? पश्य इत्यत्र कर्तरि प्रत्ययः वर्तते। कर्तुः उक्तत्वात् कर्मणः अनुक्तत्वम्, अतः अनुक्त कर्मत्व विशिष्टार्थवाचकं प्रातिपदिकं मृग प्रातिपदिकं भवति। अतः तस्मात् मृग प्रातिपदिकात् इदानीं द्वितीया स्यात्। एवञ्च किं भवति? वाक्यस्वरूपं धावति मृगं पश्य इति रूपं स्यात्। भाष्यकृता अत्र पश्य मृगो धावति इति स्वरूपस्य एकवाक्यत्वम् अङ्गीकृतम्। यदि अत्र प्रथमान्तार्थ मुख्य विशेष्यकः नैयायिक सम्मतः शाब्दबोधः अङ्गीक्रियते तदा पश्य मृगो धावति इति वाक्यस्वरूपं न स्यात्, अपितु धावति मृगं पश्य मृगपदात् द्वितीयायाः आपत्तिः स्यात्। यदि नैयायिकैः उच्यते भो अत्र वाक्यभेदः, मृगो धावति इति भिन्नं वाक्यं पश्य इति भिन्नं वाक्यम् इदं वक्तुं न शक्यते। कुतः? भाष्यकृता ईदृशस्य पदसमूहस्य एकवाक्यत्वम् अङ्गीकृतम्। यदि भगवता पतञ्जलिना ईदृशस्य पदसमूहस्य एकवाक्यत्वम् अङ्गीकृतं चेत् नैयायिकस्य अनिच्छा किमपि कर्तुं नार्हति। अतः एकवाक्यत्वं यदि अत्र प्रतिपादनीयं तदा वैयाकरणसम्मतः धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः अवश्यम् अंगीकार्यः। एवमेव तिङन्तस्थले यदि धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः नाङ्गीक्रियते, प्रत्यार्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते तदापि दूषणं। पश्यन्तु वैयाकरण दिशा मृगो धावति इत्यत्र प्रत्यार्थस्य कर्तुः प्राधान्यं यदा अङ्गीक्रियते तदा कीदृशः बोधः। पश्यतु इदानीं फलं व्यापारः द्वौ धात्वर्थौ वर्तेते। ति प्रत्यार्थः वैयाकरणनये कर्ता वर्तमानकालः एकत्वम्। एवञ्च इदानीं तत्र संयोगरूपं फलं धात्वर्थे धावने अनुकूलत्वसम्बन्धेन अन्वेति। प्रत्यार्थस्य कर्तुः प्राधान्यम् अङ्गीक्रियते तदा धात्वर्थः प्रधानीभूतः संयोगानुकूल धावन रूपः व्यापारः इदानीम् आश्रयता संबंधेन ति प्रत्यार्थे कर्तरि आश्रयतानां प्रकृते समवाय संबंधः क्रिया क्रियावतोः समवायः अंगीकृतः। एवञ्च पुनः किं भवति? कालः तस्मिन्नेव धात्वर्थ व्यापारे वैयाकरण दिशा अन्वेति। एकत्वं तावत् प्रत्यार्थे कर्तरि अन्वेति। एवञ्च प्रत्यार्थस्य कर्तुः
प्राधान्याङ्गीकारे धावत् इत्यस्मात् इदानीं बोधः भवति संयोगानुकूल वर्तमानकालिक व्यापारकर्ता एकत्व विशिष्टः। अथवा एवमपि वक्तुं शक्यते प्राचां मते संयोगानुकूल वर्तमानकालिक व्यापाराश्रयः एकत्व विशिष्टः एवं बोधः भवति। आश्रयः यः प्रत्यार्थः तस्य प्राधान्यं। पुनः ति प्रत्यार्थस्य आश्रयस्य कर्तुर्वा, आश्रयः नामत्र कर्ता इव, इदानीम् आश्रयः अभेदेन मृगपदार्थे अन्वेति। एवञ्चत्र शाब्दबोधः प्रत्यार्थस्य प्राधान्यं यदा अङ्गीक्रियते तदा बोधः भवति। कीदृशः बोधः? संयोगानुकूल वर्तमानकालिक व्यापाराश्रयः एकत्व विशिष्टः यः व्यापाराश्रयः तदभिन्नः मृगः इति बोधः जायते। किं जातम् इदानीं? धात्वर्थः संयोगानुकूल व्यापारः, ति प्रत्यार्थे आश्रये विशेषणम्, आश्रयस्तावत् अभेदेन प्रथमान्तार्थे मृगे विशेषणम्। इदानीं खण्डवाक्येन जायमाने शाब्दबोधे सर्वप्रधानीभूतः अर्थः मुख्यः विशेष्यस्तावत् भवति तत्र मृगपदार्थः। अतः एतन्मतेपि प्रत्यार्थस्य प्राधान्याङ्गीकारेपि पश्य इत्यत्र कर्मतया मृगपदार्थस्य अन्वयः अस्माभिः वक्तव्यः। यदि मृगपदार्थः कर्मतया तत्र अन्वेति तदा तस्य अनुक्तत्वात् अनुक्तकर्मवाचकात् प्रातिपदिकात् तदापि द्वितीयापत्तिः। एवञ्च धावति मृगं पश्य इति अनिष्टं रूपं स्यात्। भवन्तः अवश्यमिदं पश्यन्तु। पक्षद्वये दूषणं दीयते। प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते तदापि मृगपदात् द्वितीयायाः आपत्तिः। आख्यातस्थले प्रत्यार्थस्य कर्तुः प्राधान्यम् अङ्गीक्रियते तदापि अत्र द्वितीयायाः आपत्तिः वर्तते एव। एतावता नैयायिकानां यन्मतं प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः सोऽपि शाब्दबोधः भाष्यानुसारिभिः अस्माभिः वैयाकरणैः न आदर्तव्यः इति वदति ग्रन्थकारः। एवमेव प्रत्यार्थस्य प्राधान्यम् औत्सर्गिकं यद् वर्तते तदपि अस्माभिः त्याज्यं। कुत्र त्याज्यं? तत्र आख्यातस्थले तिङन्तस्थले प्रत्यार्थ प्राधान्यस्य त्यागः अपि कर्तव्यः। मम मते इदं दूषणं नास्ति। यतोहि तन्मते यथा मृगस्य कर्मतया अन्वयः भवति तथा अस्माकं मते मृगपदार्थस्य कर्मतया अन्वयः नास्ति। कुतः? वैयाकरणमते कीदृशः इदानीं बोधः पश्यतु। वयं वैयाकरणाः शाब्दबोधे विशिष्य आख्यातस्थले तिङन्तस्थले धात्वर्थस्य व्यापारस्य प्राधान्यम् अङ्गीकुर्मः। तदा किं भवति? मृगो धावत् इत्यस्मात् वाक्यात् शाब्दबोधः वर्णितः एव। मृगाभिन्नैककर्तृकः वर्तमानकालिकः धावनानुकूलः व्यापारः इति बोधः। अर्थात् धात्वर्थः धावनरूपः व्यापारः मनमते खण्डवाक्येन जायमाने शाब्दबोधे मुख्यः विशेष्यः भवति। इदानीं पश्य इत्यत्र कर्माकाङ्क्षायां कस्य कर्मत्वेन अन्वयः वक्तव्यः इति यदा जिज्ञासा भवति, आकाङ्क्षा भवति, तदा मनमते मृगपदार्थः धात्वर्थे विशेषणत्वेन अन्वितः। अतः तस्य मृगपदार्थस्य गौणीभूतस्य दृशिक्रियायां कर्मत्वेन अन्वयः वक्तुमेव न शक्यते। अतः इदानीं खण्डवाक्येन जायमाने शाब्दबोधे यः मुख्यः विशेष्यः कः? धावनरूपः व्यापारः। तस्यैव व्यापारस्य इदानीं पश्य इत्यत्र दृशिक्रियायां कर्मत्वेन अन्वयः वक्तव्यः। अतः अस्माकं मते अन्वयबोधः कथं भवति पश्यतु। अस्माकं मते बोधः भवति मृगाभिन्नैककर्तृक वर्तमानकालिक धावनानुकूल व्यापार कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं दर्शनं। पश्य इत्यत्रापि वैयाकरणानां मते धात्वर्थ मुख्य विशेष्यकः बोधः। मनमते तु अस्माकं मतम् अत्र सुस्पष्टं वर्तते। तत्र ज्ञाधातुर्भवेत्, दृशधातुर्भवेत्, यः कश्चनपि धातुर्भवेत्, सर्वत्र सर्वेषु धातुषु अस्माभिः द्वौ अर्थौ अङ्गीक्रियते। एकं फलं द्वितीयस्य अर्थः व्यापारः। अतः अत्रापि दृशधात्वर्थः चाक्षुषज्ञानानुकूलः व्यापारः। पुनश्च अत्र लोडर्थः प्रेरणा। पुनः अत्र लोडर्थः कर्ता। कर्ता च अत्र योग्यतानुसारेण युष्मदर्थः भवति।
अतः त्वमिति पदम अध्याह्रियते। मन्मते किं भवति? युष्मदर्थः लोडर्थ कर्तरि अभेदेन विशेषणं भवति। अतः युष्मदर्था अभिन्नः यह आश्रयः यह कर्ता तस्य कर्तुः वृत्तित्व संबंधेन दर्शनानुकूल व्यापारे अन्वयः दर्शने अन्वयः पुनः प्रेरणायाः अपि धात्वर्थे अन्वयः भवति। एवञ्च मन्मते शाब्दबोधः भवति युष्मदर्था भिन्नः एकत्व विशिष्टः यः कर्ता तद्वृत्तिः प्रेरणा विषयीभूतः चाक्षुष ज्ञानानुकूलः व्यापारः। यदा सामान्येन उच्यते अस्माभिः तदा तु एवमेव सर्वत्र लिख्यते त्वत्कर्तृकं प्रेरणा विषयीभूतं दर्शनम्। अत्र क्लेशः नास्ति, किन्तु छात्राणां बोधः न जायते। दर्शनम् इत्यत्र किं फलं, कस्य व्यापारः, कस्य पदार्थस्य कुत्र केन सम्बन्धेन अन्वयः इति बोधः न जायते। अतएव अहं वदामि, भवन्तः ये अध्यापकाः सन्ति, भवेन्नां क्वचित् क्वचित् स्खलनम् अस्माकमपि भवति, चिन्ता नास्ति, किन्तु छात्राणां पुरतः सर्वान् पदार्थान् उक्त्वा सर्वान् सम्बन्धान् उक्त्वा शाब्दबोध प्रक्रिया प्रदर्शनीया। नो चेत् आजीवनम् एकस्यापि वाक्यस्य सम्यक् शाब्दबोधः अस्माभिः अवगन्तुं न शक्यते। अतः मन्मते इदानीम् आहत्य बोधः भवति मृगा एकत्व विशिष्ट मृगा भिन्नः एकत्व विशिष्टः यः कर्ता तद्वृत्तिः वर्तमानकालिकः संयोगानुकूलः व्यापारः तत्कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं दर्शनम्। एवञ्च क्रिया मुख्य विशेष्यकः धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः यदा अस्माभिः अङ्गीक्रियते तदा पश्य इत्यत्र कर्मत्वेन प्रधानीभूतः धात्वर्थः व्यापारः अन्वेति। यद्यपि मन्मतेऽपि अत्र कर्मीभूतः व्यापारः अनुक्तः अनुक्तत्वात् अत्रापि द्वितीया प्राप्नोति, किन्तु द्वितीया कथं न जायते तत्र वैयाकरणाः वदन्ति। पश्यतु, मन्मते कर्मवाचकं पदं किं, कर्मोपस्थापकः शब्दः कः, तदा द्वौ शब्दौ भवितुम् अर्हतः। एकस्तावत् धातुः अथवा धावत् इति तिङन्तं पदं। यदा वाचक शब्दस्य प्रयोगः तदा तु धातुः एव वक्तुं शक्यते, किन्तु उभयथापि लिखितम्। अत्र व्यापारस्य उपस्थापकं पदं तत्र धावत् इति वर्तते एव। अतः कर्मोपस्थापकः धातुः आख्यातं वा यदा भवति तदा उभयोः द्वितीयायाः योग्यता नास्ति, यतोहि द्वितीया संज्ञा अम् औट् सस् एतेषां त्रयाणां प्रत्ययानां वर्तते। इमे त्रयः प्रत्ययाः ज्ञाप्रातिपदिकात् इत्यस्य अधिकारे पठिताः। अतः प्रातिपदिकादेव अमादयः प्रत्ययाः जायन्ते। इदानीं धावत् इत्यत्र यः धातुः यः वा प्रत्ययः वर्तते अथवा प्रत्ययान्तं धावत् इति पदं तत्र धातुः तिङन्तं वा द्वयोरपि प्रातिपदिक संज्ञा नास्ति। अतः अप्रातिपदिकत्वात् कर्मोपस्थापकत्वेपि वैयाकरणानां नये धातोः तिङन्तात् पदाद् वा तत्र द्वितीयायाः आपत्तिर्नास्ति। किन्तु नैयायिकानां मते अथवा प्रत्ययार्थस्य प्राधान्यं ये अंगीकुर्वन्ति तिङन्तस्थले तन्मते मृगपदार्थस्य कर्मत्वेन दृशिक्रियायाम् अन्वयात् कर्मोपस्थापकम् इदानीं पदं भवति मृगेति पदं, तच्च प्रातिपदिकं, तत्र द्वितीयायाः योग्यता वर्तते। अतः तत्र द्वितीयायाः आपत्तिः स्यात्। एवञ्च भाष्यकृता यद् वाक्यस्वरूपं वर्णितं तत्स्वरूपं भज्येत। भाष्यकारस्य वाक्यमिदं वर्तते पश्य मृगो धावति। इदानीं नैयायिकानां मते वाक्यस्वरूपं भवति धावति मृगं पश्य, तच्च नेष्टम् इति वैयाकरणाः वदन्ति। यद्यपि गतदिनेपि मया प्रतिपादितम्, इदं वाक्यस्वरूपं भाष्ये नास्ति। इदं वाक्यस्वरूपं क्रियासमुद्देशे भर्तृहरिणा प्रोक्तं वर्तते, किन्तु ईदृशं वाक्यं भाष्यकृता भाष्ये दत्तमस्ति। तत्रत्यं वाक्यमस्ति अपाक्षीत् देवदत्तो अवेहि देवदत्तः अपाक्षीत् इति अवेहि जानीहि इति वाक्यं वर्तते। अवेहि इत्यत्रापि ज्ञानानुकूल व्यापारः अर्थः। तत्र कर्मतया अस्माकं मते व्यापारस्य अन्वयः भवति, न तु देवदत्तस्य। नैयायिकानां मते तु प्रथमान्तार्थस्य देवदत्तस्य तत्र अवेहि इत्यत्र क्रियायाम् अन्वयः स्यात्,
कर्मवाचकत्वात् प्रातिपदिकत्वाच्च देवदत्त पदात् द्वितीयायाः आपत्ति न्यायमते स्यात्। पश्य मृगो धावति मृग पदात् यदा द्वितीया जाता तदा कथंचित् नैयायिकैः इदं वक्तुं शक्यते अप्रथमा सामानाधिकरण्यात् अत्र सत्री प्रसंगः एवञ्च धावन्तं मृगं पश्य इति वाक्यस्वरूपं तु साधु इदं वक्तुं शक्यते। अतएव भाष्यकृता तादृशं वाक्यं नैव प्रदर्शितं। कीदृशं वाक्यं दत्तम् अपाक्षित देवदत्तो अवेहि। अत्र स्थले वर्तमान कालस्य अभावात् लटः अभावेन अत्र सत्री प्रसंगः एव नास्ति। अतः ईदृशे स्थले नैयायिकैः सत्री प्रत्ययस्य आपादनं कृत्वा वाक्यस्य साधुता कथमपि वक्तुं न शक्यते। अतः वस्तुतः अत्र द्वितीयायाः आपत्ति भाष्यकृता दत्ता वर्तते। नैयायिकाः वदन्ति भो पश्य मृगो धावति इत्यत्र तु मन्मते दूषणं नास्ति। मृगपदात् यदा द्वितीया भवति तदा अप्रथमा समानाधिकरण्यात् द्वितीयान्तेन सामानाधिकरण्यं धावति इत्यस्य वर्तते इति कृत्वा तत्र नित्यं सत्री प्रत्ययः भवति। एवञ्च धावन्तं मृगं पश्य इति रूपं तु साधु। एवमेव वाक्यस्वरूपं स्यात्। तदापि उच्यते धावन्तं मृगं पश्य इति वाक्यस्य साधुत्वेपि पश्य मृगो धावति इति वाक्यस्य विलयः एव स्यात्। कदापि ईदृशं वाक्यं भवितुं नार्हति न्यायमते। मन्मते तु वाक्यद्वयमपि भवति। अत्र भवद्भिः सर्वैः श्रोतव्यम्। अतएव मया किञ्चितितं यद्यपि प्रायेण केचन चिन्तयन्तः भवेयुः शाब्दबोध प्रक्रिया प्रायेण बहुदिनं जातं, किन्तु कथम् उच्यते प्रायेण शाब्दबोध प्रक्रियायां महान् क्लेशः यदि अस्माकम् अध्यापनेन भवतां कश्चन लाभः तर्हि अस्माकम् उपकारः। अतएव पुनः पुनः उच्यते। इदानीं तत्र पश्य मृगो धावति इत्यत्र वाक्यद्वयं साधु मन्मते। पश्य मृगो धावति इदमपि वाक्यं साधु, धावन्तं मृगं पश्य इदमपि वाक्यं साधु। नैयायिकानां मते वाक्यद्वयस्य साधुत्वं वक्तुं शक्यते इत्यत्र संशयः नास्ति। अहं वदामि अग्रे, किन्तु गौरवं तेषां मते वर्तते। किं गौरवं तदहम् अग्रे प्रतिपादयामि। किन्तु मन्मते वाक्यद्वयं भवति। न केवलं मन्मते, लोके वाक्यद्वयमपि दृश्यते, किन्तु अभिप्रायभेदः वर्तते। कः अभिप्रायः? यदा पश्य क्रियायां दृशि क्रियायां मृगस्यैव कर्मत्वेन अन्वयः चिकीर्षितः तदा तु धावन्तं मृगं पश्य इति वाक्यस्वरूपम् अस्माभिरपि इष्यते। किन्तु यत्र मृगदर्शने तात्पर्यं नास्ति। मृगं दर्शयितुं वक्ता नेच्छति, अपि तु मृगस्य यद् विलक्षणम् उत्कटं धावनं तद्धावनं दर्शयितुं यदा वक्ता इच्छति तदा तु पश्य मृगो धावति इदमेव वाक्यस्वरूपम्। किन्तु नैयायिकैः सर्वत्रैव प्रथमान्तार्थस्य मुख्यविशेष्यता अङ्गीक्रियते। तन्मते धावन्तं मृगं पश्य इति वाक्यस्य साधुता भवति, किन्तु मृगो धावति पश्य इति वाक्यस्य साधुता नास्ति। यद्यपि तैः उच्यते पश्य इति पृथक् वाक्यं, धावति मृगः इति पृथक् वाक्यं, पुनः पश्य इत्यत्र पश्य इत्यस्य शाब्दबोधः जातः। तम इति पदस्य अध्यारः क्रियतां। यदा उच्यते पश्य कं तं, धावति मृगः तं पश्य। एवं करणे यद्यपि भूषणे लिखितं तमिति पदाध्यारे वाक्यभेदः, वस्तुतः वाक्यभेदः नास्ति। अत्र तमिति पदस्य अध्यारेपि कथंचित् नैयायिकाः एकवाक्यत्वं प्रतिपादयन्ति। कुतः? पश्य इति उच्यमाने कम् इति आकांक्षा वर्तते। ताम् आकांक्षां पूरयितुं मृगः इति वक्तुं शक्यते। विभागे सति साकांक्षं भवति, अतः एकवाक्यत्वम् अत्र वक्तुं शक्यते। किन्तु इयम् एकवाक्यता वाक्यैकवाक्यता भवति। अस्माभिः पदैकवाक्यता इष्यते। पदैकवाक्यतानाम् एकैकं पदम् एकैकः पदार्थः क्रमशः मुख्यविशेष्यता पर्यन्तं गच्छति, तदा पदैकवाक्यता। खण्डवाक्यार्थः एकः क्रियते, तस्य विशिष्टस्य पुनः तम् इत्यादि पदाकांक्षया यदि तत्र अन्वयः क्रियते तदा तु वाक्यैकवाक्यता भवति। सा वाक्यैकवाक्यता
गौरवग्रस्ता इति कृत्वा नैयायिकमतम् अस्माभिः नाङ्गीक्रियते। मनमते अत्र पदैकवाक्यता अस्ति। किञ्च वैयाकरणाः वदन्ति भो यत्र तात्पर्यं यादृशमस्ति तादृशः एव शाब्दबोधः इति भवतां नैयायिकानाम् अभिप्रायः। यतोहि नैयायिकाः कण्ठरवेण सर्वदा वदन्ति अनुभवः एव अस्माकं शरणं। यत्र यादृशी अनुभूतिर्जायते तादृशः शाब्दबोधः अस्माभिः वर्ण्यते। भवन्तः वैयाकरणाः तत्र शब्दानुगामिनः तत्र तत्त्वं भवन्तः न पश्यन्ति। यथा भवताम् उक्तिर्वर्तते शब्दप्रमाणकाः वयं यच्छब्दाः तदेव अस्माकं प्रमाणं। मनमते तथा नास्ति। यत्र यादृशी अनुभूतिः तादृश एव शाब्दबोधः इति नैयायिकाः। तं मतमपि अङ्गीकुर्मः तर्हि सर्वत्र पदाध्यारः कर्तुं न शक्यते। वाक्यद्वयं दत्तं वर्तते, बहु सम्यक् भाति। यद्यपि तत्रापि यथा कथञ्चित् वर्णनं कर्तुं शक्यते। एकं वाक्यमस्ति, पश्य मेघो गर्जति। मेघः गर्जति, अत्र पश्य इति पदं वर्तते। अत्र पश्यतु, तम् इत्यस्य अध्यारः कर्तुं शक्यते किम्? तत्र पुनः पूर्वम् एकं वाक्यमस्ति, शृणु मेघो गर्जति। पुनः एकं वाक्यमस्ति, पश्य मेघो गर्जति इति वाक्यद्वयं वर्तते। शृणु मेघो गर्जति इत्यत्र तम् इति पदस्य अध्याहारः कर्तुमेव न शक्यते। यतोहि श्रावणप्रत्यक्षं मेघस्य न भवति, गर्जनस्य भवति। शब्दे एव श्रावणप्रत्यक्षविषयता। अतः अत्र अगत्या तम् इत्यादिकं पदं विना अस्माभिः किं करणीयं? गर्जनरूपस्य शब्दनस्य शृणु इत्यत्र कर्मत्वेन अन्वयः कार्यः। नैयायिकाः अत्र किमपि कर्तुं नार्हन्ति। किन्तु मनमतेपि क्वचित् क्वचित् अध्यारः कर्तव्यः एव। कुत्र? पश्य मेघो गर्जति। अत्र ईदृशे स्थले धात्वर्थस्य गर्जनस्य पश्य इत्यत्र चाक्षुष प्रत्यक्षे विषयता न भवति, अपितु मेघं पश्य इत्येव अर्थः विवक्षितः वर्तते। एतावता ईदृशे स्थले अस्माभिः अगत्या तम् इति पदस्य अवश्यम् अध्याहारः कर्तव्यः। किन्तु पश्य मृगो धावति, धावन्तं मृगं पश्य लोके वाक्यद्वयम् अभिप्रायभेदेन प्रयुज्यते। सच अभिप्रायः तदा एव संगतः भवति, तदा एव संगच्छते यदा अस्माभिः वैयाकरणानां मतम् अङ्गीक्रियते। अतः वैयाकरणाः धात्वर्थ मुख्य विशेष्यकं शाब्दबोधं वर्णयन्ति। किन्तु यथा सर्वादौ शाब्दबोध प्रक्रियायाम् अस्माभिः प्रतिपादितं, यत्र यत्र वैयाकरणाः नैयायिकानां खण्डनं कुर्वन्ति तत्र तत्र बलात् कुर्वन्ति क्वचित् क्वचित्। प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः सर्वत्रैव नैयायिकैः अङ्गीक्रियते इति न इति कश्चन आग्रहः तेषां नास्ति। तैः क्वचित् क्वचित् पश्य मृगो धावत् इत्यादिषु स्थलेषु धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः अपि अङ्गीकर्तुं शक्यते, कश्चन आग्रहः नास्ति। किन्तु यत्र यत्र अस्माभिः खण्डनं कृतं तत्र तत्र सर्वत्र नैयायिकानां मते प्रथमान्तार्थ विशिष्य तत्रापि नव्य नैयायिकानां मते प्रथमान्तार्थ मुख्य विशेष्यकः एव शाब्दबोधः सर्वत्र भवति इति मत्वा अस्माभिः खण्डनं क्रियते। प्राचीनैः नैयायिकैरपि क्वचित् क्वचित् क्रिया मुख्य विशेष्यकः शाब्दबोधः अङ्गीकृतः। कुत्र ग्रन्थे अङ्गीकृतः? ग्रन्थः मया स न दृष्टः, किन्तु यथा भैरवी टीकायां लिखितं वर्तते, चिरन्तन मते चिरन्तन नैयायिक मते क्रिया विशेष्यकः बोधः वर्तते इति तत्र तत्र टीकायां लिखितं। स ग्रन्थः भवतापि अन्वेषणीयः। अस्तु, अतएव पश्य मृगो धावति इत्यत्र अस्य वाक्यस्य संगतिर्भवेत् इति कृत्वा, एकवाक्यत्वं भवेत् इति कृत्वा धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः आवश्यकः इति वैयाकरणानां मतं। पुनरपि शब्दरत्ने मतमेकम् आगतं, भो अत्र प्रथमा तु सिद्धा एव, कथं द्वितीया आपद्यते? यद्यपि मृगस्य कर्मत्वेन पश्य इत्यत्र अन्वयः वर्तते, तथापि द्वितीया न भवति। अन्तरङ्गत्वात् प्रथमा एव प्रवर्ततां। कुतः? पश्यतु, धावति इति एकं तिङन्तं, पश्येति द्वितीयं तिङन्तं। तत्र दृशिक्रियां प्रति मृगपदार्थः कर्मकारकं। दृशिक्रियायां कर्मत्वेन मृगस्य अन्वयः वर्तते, किन्तु धावनक्रियायां कर्तृत्वेन मृगपदार्थस्य अन्वयः वर्तते। अतः धावनं प्रति मृगः कर्ता, दर्शनं प्रति मृगः कर्म। एवञ्च मृगपदार्थे
कर्तृत्वमपि अस्ति, कर्मत्वमपि अस्ति, शक्तिद्वयं तत्र राजते। कर्तृत्वशक्तिः इदानीं धावत् इत्यत्र ति प्रत्ययेन अभीता उक्ता वर्तते। अतः अभीते प्रथमा अथवा तत्तच्छक्तौ उक्तायां प्रात्पदिकं प्रात्पदिकार्थे विद्यमानं भवति। अतः प्रात्पदिकार्थमात्रे प्रथमा इत्यंशेन तत्र प्रथमा प्राप्नोति। सा च प्रथमा अंतरंगा। कुतः? धावति मृगः एतावन् मात्रम् अपेक्ष्य तत्र प्रथमा प्राप्ता, किंतु धावति मृगः पश्य इति बहिर्भूतां दृश्यक्रियां प्रति कर्मत्वमादाय तत्र द्वितीया प्राप्नोति। अतः अंतरंगत्वात् प्रथमया भाव्यं कथं द्वितीयायाः आपादनम् इदानीं क्रियते इति प्रश्नः भवति। तत्र उच्यते यद्यपि प्रथमा प्रात्पदिकार्थमात्रे अंतरंगा धावती प्रति यत् कर्तृत्वं वर्तते तच्च कर्तृत्वम् उक्तं वर्तते, किन्तु असिद्धं बहिरंगम अंतरंगे इति परिभाषायाः बाधिका एका परिभाषा सर्वत्र प्राप्यते। यद्यपि परिभाषेन्दुशेखरे अस्य स्वरूपम् अन्यथा वर्णितं, किन्तु टीकासु तत्र तत्र इयं परिभाषा अवश्यम् अवाप्यते। प्रधान कार्यं सर्वतो बलवत्। प्रधान कार्यं सर्वतो बलवत् अर्थात अपवादभूतं कार्यं, अंतरंगभूतं कार्यं, पर कार्यं, नित्य कार्यं वा भवेत्, सर्वाणि कार्याणि प्रबाध्य प्रधान कार्यं प्रवर्तते बलवत्वात्। लोक दृष्टान्तः यत्र वर्तते, यथा स्वीयं किमपि कार्यं वर्तते अध्यापकस्य, किन्तु संस्था प्रमुखस्य, प्राचार्यस्य, कुलपतेर्वा किञ्चित् कार्यं, कुलपतिः वदति भवता अस्मिन् काले इदं कार्यं करणीयं, किन्तु स्वस्य गृहस्य किञ्चित् कार्यमस्ति, तदा अस्माभिः किं क्रियते? अन्तरङ्गमपि स्वीयं गृहकार्यं विहाय प्रधानस्य कार्यम् अस्माभिः सम्पाद्यते। पुराकाले यदा राजा आसीत् तस्मिन् काले तत्र आरक्षी राजपुरुषः स्वीयम् अन्तरङ्गं कार्यं विहाय अपि राज्ञा प्रोक्तं कार्यमेव पूर्वं प्रतिपादयति, यतः प्रधान कार्यं बलवत् सर्वापेक्षया बलवद् भवति। अतः अत्र प्राधान्यञ्च नैव अर्थ प्राधान्यं, यद्यपि ईदृशः विचारः अत्र नास्ति क्वचित्, तथापि तत्र महावाक्येन यः सर्वापेक्षया मुख्यः प्रधानम् अस्ति स एव अत्र प्रधानमुच्यते। प्रधानं प्रधानमिति प्रायेण अस्माभिः उच्यते। किमर्थं? प्रधान शब्दः नित्यनपुंसकः, अतएव फले प्रधानं व्यापारः प्रधानः व्यापारः इति न लिखति। प्रायेण अस्माभिः कोशः बहुत्र दृष्टः, यद्यपि पुल्लिङ्गः अस्ति, किन्तु मुख्ये अर्थे अस्य शब्दस्य नपुंसकत्वमेव। अतः इदानीं पश्य मृगो धावति इति वाक्येन जायमाने शाब्दबोधे मुख्या विशेष्यता दर्शने वर्तते, न तु धावने। अतः यद्यपि धावन क्रिया निरूपितं कर्तृत्वम् उक्तं, किन्तु प्रधानीभूता यादृशी क्रिया तादृशीं दृशी क्रियां प्रति यत् कर्मत्वं तच्च कर्मत्वम् इदानीम् अनुक्तं वर्तते इति कृत्वा प्रधानानुरोधिनी या खलु द्वितीया वर्तते सा द्वितीया इदानीं प्रधान कार्यं भवति। अतः प्रधान कार्यत्वात् अत्र द्वितीया एव प्रवर्तते, न तु प्रथमा। एवं यद्यपि शब्दरत्नेऽपि प्रतिपादितं, नायं पक्षः नूतनः अवश्यं ग्रन्थे अस्ति। अतः अत्र तत्र अन्तरङ्गत्वात् मृगः इत्यत्र प्रथमा, अनन्तरं दृशि क्रियायाम् अन्वयेऽपि जातसंस्कारो न निवर्तते इति कृत्वा द्वितीयायाः आपत्तिर्नास्ति इत्यपि नैयायिकैः वक्तुं न शक्यते। अयं विषयः महता समारम्भेण स्वयमेव मूलकृता हरिदीक्षितेन च प्रतिपाद्यते। यत्र शक्तिद्वयं भवति तत्र कां शक्तिमादाय का विभक्तिर्जायते, इयं विवेचना अत्रैव ग्रन्थे अग्रे अस्माभिः क्रियते। एवञ्च पश्य मृगो धावति इत्यस्य एकवाक्यत्व सम्पादनाय अस्माभिः किं करणीयं? व्यापार मुख्य विशेष्यकः शाब्दबोधः प्राचां वैयाकरणानां मते, अथवा धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः नव्यानां वैयाकरणानां मते अवश्यं वाच्यः। नैयायिकानां यन्मतं तन्मतं यदि प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः सर्वत्र भवति इति दृढं मतं वर्तते, तन्मतम् अस्माभिः वैयाकरणैः अनादरणीयमेव ऋषिवचन विरुद्धत्वात्। तत्र पाणिनेः, पतञ्जलेः, कात्यायनस्य च तत्र अस्वीकृतत्वात्। एवञ्च
पश्य मृगो धावति इत्यत्र एक वाक्यत्व संपादनाय अस्माभिः व्यापार मुख्य विशेषकः शाब्दबोधः इति युक्तिरपि अत्र प्रदर्शिता। इत्यत्र मृगकर्तृकं यद्धावनं तद्धावनं दृशि क्रियायां कर्म भवति। प्रधानं तु अत्र दृशि क्रिया एव। प्रधानन्नां मुख्यं विशेष्यं तत्र अत्यन्तं मधुरं। व्याकरण विषयान् यादृशैः ललितपदैः प्रतिपादयति भर्तृहरिः तादृशं पदं वाक्यम् अन्यत्र व्याकरणग्रन्थे अस्माभिः नावलोक्यते। पश्यतु किं वदति। सुबन्तं हि यथानेकं तिगन्तस्य विशेषणं तथा तिगन्तमप्याहुस् तिगन्तस्य विशेषणं। सरलं पद्यम्। अर्थः यथा गीतायाः पद्यानि श्रुत्वा अर्थबोधः जायते तथा अत्रापि अर्थबोधः। इदानीं वदति सुबन्तं हि यथानेकं तिगन्तस्य विशेषणं। सुबन्तं पदं यथा तिगन्तस्य विशेषणं भवति तत्रापि अनेकं सुबन्तं। पश्यतु कर्तृवाचकं कर्मवाचकं करणोपस्थापकम् अधिकरणोपस्थापकम् अनेकानि सुबन्तानि पदानि कुत्र विशेषणानि भवन्ति? क्रियायां तिगन्ते। अर्थात वस्तुतः अत्र टीकायाम् इदं लिखितम् अनेकं सुबन्तं तिगन्ते आख्याते विशेषणं भवति। गतदिने अस्माभिः प्रतिपादितं बहुधा प्रतिपादितं वस्तुतः शब्दः शब्दं प्रति विशेषणं विशेष्य वा न भवति अपितु अत्र अर्थः एव शब्दरत्ने हरिदीक्षितेन प्रोच्यते। यथा अनेक सुबन्तार्थाः तिगन्तार्थ क्रियां प्रति विशेषणताम् अनुभवन्ति तथैव तिगन्तमपि तिगन्तस्य विशेषणं भवति। देवदत्तः अस्थाल्यां तण्डुलं पचति इत्यत्र देवदत्तः तण्डुलम् अस्थाल्याम् इत्यादीनि सुबन्तानि पदानि पचति इत्यत्र तिगन्ते यथा विशेषणानि भवन्ति तद्वदेव पश्य मृगो धावति इत्यत्र पश्येति तिगन्ते धावतीति तिगन्तं विशेषणं भवति। तर्हि इदानीं भवता उच्यते धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः स शाब्दबोधः तु न भवति। इदानीम् अत्र सः पन्था भवद्भिरेव त्यक्तः। कथं? यदि धावति इति तिगन्तं पश्य इत्यत्र विशेषणं तदा आख्यातार्थे क्रिया मुख्य विशेष्यकः शाब्दबोधः न जातः। तत्र वैयाकरणा वदन्ति भो तथा नास्ति। अस्माकम् अभिप्रायः वर्तते आख्यातस्थले तिगन्तस्थले धात्वर्थ क्रियायां मुख्य विशेष्यत्वं तावत् सोत्तर प्रत्यार्थ निष्ठ प्रकारता निरूपिता विशेष्यता ग्राह्या। धावति इत्यत्रापि ति प्रत्यार्थः यः कर्ता स कर्ता धात्वर्थ धावनं प्रति विशेषणम्। अतः प्रत्यार्थनिष्ठ प्रकारता निरूपित विशेष्यत्वमेव प्राधान्यम आख्यात स्थले न तो क्रियांतरम प्रत्यपि विशेष्यत्वम अस्माभिः प्रतिपाद्यते। इदं तत्त्वं यद्यपि अत्र टीकायाम् अग्रे उच्यते। एवञ्च सुबन्तं हि यथानेकं यथा अनेकं सुबन्तं तिगन्तस्य विशेषणं भवति। देवदत्तः अस्थाल्यां तण्डुलं पचति अनेकं सुबन्तं किं किं देवदत्तः अस्थाल्यां तण्डुलम् इत्यादीनि अनेकानि पदानि पचति इत्यत्र तिगन्ते यथा विशेषणानि भवन्ति तद्वदेव पश्य मृगो धावति अपाक्षित देवदत्तो अवेहि इत्यादिषु स्थलेषु तिगन्तमपि तिगन्तं प्रति विशेषणं भवति। अर्थात् अत्र यद्यपि त्रीणि मतानि दृष्टानि अर्थात् त्रयः सम्बन्धाः दृष्टाः सन्ति। इदं भवद्भिः अवश्यम् अनुसन्धेयं। धात्वर्थः धात्वर्थं प्रति क्वचित् कर्तृत्वेन अन्वेति क्वचित् कर्मत्वेन अन्वेति क्वचित् करणत्वेन। त्रयः पक्षाः दृष्टाः सन्ति। पचति भवति इत्यत्र भवनक्रियां प्रति पाकक्रियायाः कर्तृत्वेन अन्वयः भवद्भिः सर्वैः वैयाकरणैः ज्ञायते। पश्य मृगो धावति इत्यत्र धावनस्य पश्य इत्यत्र कर्मत्वेन अन्वयः अर्थात् क्रियाकर्तृभावः सम्बन्धः एकत्र क्रियाकर्मभाव सम्बन्धः वैयाकरण दिशा क्वचित् क्रियाकरणभाव सम्बन्धः यथा अग्रे उच्यते यो अश्वमेधेन यजते सः ब्रह्महत्यां तरति अश्वमेधेन ज्योतिष्टोमेन इत्यादिषु तृतीया कथमस्ति तदा तत्र उक्तं यागः भावनां प्रति करणम्। अतः भावनां प्रति यत् करणत्वं यागे वर्तते तस्मिन् यागे अभेदान्वयी ज्योतिष्टोम पदार्थः वर्तते इति कृत्वा
तद्वाचकात् प्रातिपदिकात् करणे तृतीया इति अत्र शब्दरत्ने भणितम्। किन्तु मंजूषा ग्रन्थावलोकनीयः। अत्र दत्तपुत्र प्रसंगः अहं श्रावयामि। तत्रापि अन्यथा उपपादनं नागेशेन कृतमस्ति। अतः क्रियायाः क्रियान्तरं प्रति सम्बन्धद्वयमेव तैः अङ्गीकृतं। क्रियाकर्तृभावः क्रियाकर्मभावसम्बन्धस्य। पचति भवति इत्यत्र कर्तृत्वेन अन्वयः, पुनः पश्य मृगो धावति इत्यत्र कर्मत्वेन अन्वयः। एवं अन्वयप्रकारः तत्र दृश्यते। तदेव वदति सुबन्तं हि यथानेकं तिगन्तस्य विशेषणं तथा तिगन्तमप्याहुस्तिगन्तस्य विशेषणम्। एवं पचति भवति इत्यस्य पचि क्रिया भवति इत्यर्थः। इदानीं यदा अस्माभिः धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते तदा पचति भवति इति वाक्यात् अत्र बोधः भवति, पाकक्रिया भवति। कथं शाब्दबोधः पश्यतु। यद्यपि ग्रन्थकर्त्रा टीकाकर्त्रा वा यत्र क्वापि ईदृशाः विषयाः प्रतिपाद्यन्ते तत्र तत्र शब्दानाम् अल्पत्वं भवेत् इति कृत्वा सम्पूर्णः शाब्दबोधः नैव प्रोच्यते। किन्तु अहम् इदानीं वदामि। पचति पच धातुः अत्र अर्थौ द्वौ वर्तेते। विक्लित्तिः व्यापारस्य अधिश्रयणादि व्यापारः प्राचाम्यते खण्डशक्तया द्वौ अर्थौ प्रतीयेते। पुनः ति प्रत्ययार्थः कर्ता प्राचाम्यते आश्रयः कर्तानाम् आश्रयः। वर्तमानकालः एकत्वञ्च। एकत्वं तावत् ति प्रत्ययार्थे आश्रये आश्रयस्तावत् वृत्तित्वसम्बन्धेन व्यापारे विक्लित्तिस्तावत् अनुकूलत्वसम्बन्धेन व्यापारे वर्तमानकालः अपि तस्मिन्नेव व्यापारे। एवञ्च पचत् इत्यस्मात् बोधः भवति एकत्वविशिष्टः यः आश्रयः तद्वृत्तिः विक्लित्तिजनकः वर्तमानकालिकः व्यापारः। वैयाकरणानां नये शाब्दबोधः। कर्तृप्रत्ययस्थले प्राचां नव्यानां कश्चन विवादः नास्ति इति कृत्वा। एवञ्च एकत्वविशिष्टः यः कर्ता तद्वृत्तिः विक्लित्तिजनकः वर्तमानकालिकः व्यापारः। इदानीं भवति इत्यत्रापि भवति इत्यत्र तथैव वर्तते। भवति इत्यत्र ति प्रत्ययार्थः एकत्वविशिष्टः आश्रयः। भवनं धात्वर्थः। भवनं नाम सत्तानुकूलः व्यापारः। इदानीं अस्माभिः भवनक्रियायां कर्ता वर्तते तिवर्थः। भवति इत्यत्र ति प्रत्ययार्थः। स च ति प्रत्ययार्थः कर्ता कः तदा उच्यते ति प्रत्ययार्थे एकत्व विशिष्टे आश्रये अभेदेन तत्र पाकक्रियायाः अन्वयः भवति। पश्यतु। एवञ्च अत्र शाब्दबोधः भवति एकत्व विशिष्टः यः आश्रयः तद्वृत्ति विक्लित्तिजनक वर्तमानकालिक व्यापारा अभिन्नः एकत्व विशिष्टः यः कर्ता तद्वृत्तिः वर्तमानकालिकः सत्तानुकूलः व्यापारः। किं भवति अत्र पश्यतु। अर्थात् भवनक्रियायाः यः कर्ता वर्तते स कर्ता अन्यः कश्चन पदार्थः नास्ति, अपितु पचत् इति पदेन मुख्यतया प्रधानतया उपस्थापितः धात्वर्थः व्यापारः एव तत्र कर्ता। एवञ्च भवनक्रियायां पाकक्रियायाः कर्तृत्वम् अत्र प्रतीयते। हिंदी भाषायां शाब्दबोधः भवति वर्तमानकालिक जो पाक क्रिया है वो पाक क्रिया की सत्ता है। अर्थात यहाँ जो सत्ता बतलाई जा रही है वह किसी कर्ता अन्य की नहीं, अपितु सत्ता क्रिया का कर्ता पाक क्रिया है, विक्लित्ति अनुकूल व्यापार है। माने विक्लित्ति अनुकूल व्यापार है। अमुम अर्थम बोधयितुम पचति भवति इति वाक्यस्य प्रयोगः भवति। यद्यपि अत्र अस्य वाक्यस्य साधुता नैयायिकैरपि वक्तुं शक्यते, किन्तु तेषां भिन्नः अभिप्रायः स्यात्। कुतः? पश्यतु। प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते तदा पचति इत्यत्र चैत्रः इत्यादिकं पदं प्रथमान्तं किञ्चित् अवश्य मानीयम्। एवञ्च तन्मते बोधः भवति विक्लित्तिजनक व्यापारजनक वर्तमानकालिक कृत्याश्रयः चैत्रः। स एव चैत्रः कथम् इदानीं? तदा सत्तानुकूल व्यापारानुकूल कृत्याश्रयः अथवा सत्ताश्रयः चैत्रः। जह चैत्रः पाकक्रियाश्रयः स एव चैत्रः भवनक्रियाश्रयः। अर्थात भवनक्रियां प्रति पाकक्रियां प्रति प्रथमान्तार्थस्य यस्य कस्यचित् चैत्रादेः कर्तृत्वं प्रतीयते, पाकक्रियायाः कर्तृत्वं नैव प्रतीयते। इदानीं तु भवनक्रियां प्रति पाकक्रियायाः कर्तृत्वं प्रतिपादनीयं, तच्च कर्तृत्वं वैयाकरणमते घटते न तु नैयायिकमते। अतः नैयायिकानां मतं न युक्तं। पचति भवति इति वाक्यस्य अस्मिन् अर्थे साधुता
अस्माभिः नोक्ता अपि तु स्वयं भुवादिसूत्रे भगवता पतंजलिना अस्मिन्नेव अर्थे अस्य वाक्यस्य साधुता प्रोक्ता वर्तते। अतएव भगवान भाष्यकारः तत्र ब्रवीति, किं ब्रवीति, तत्र भवनक्रियायाः पचादिक्रियाः कर्तृयो भवन्ति। अर्थात भवति इति सामान्य क्रिया, सत्ता क्रिया, तां क्रियां प्रति गमनक्रियायाः कर्तृत्वं, पाकक्रियायाः कर्तृत्वं, अन्यस्याः यस्याः कस्याश्चिदपि विशेषक्रियायाः कर्तृत्वं भवतीति कृत्वा पचति भवति, गच्छति भवति, पठति भवति इत्यादीनां वाक्यानां साधुता अत्र वर्णयितुं शक्यते। यद्यपि न्यायमतेपि अत्र वाक्यस्य साधुता भवितुमर्हति। कुतः? अत्र प्रथमान्तं पदं नास्ति, अतः पचति इति वाक्यात् विक्लित्तिजनक व्यापारानुकूल कृतिरेव बोधः। अर्थात विक्लित्तिजनक व्यापारजनक वर्तमान कालिक कृति प्रत्यार्थस्य कृते प्राधान्य। प्रथमान्तं पदमेव नास्ति, तस्यामेव कृतौ भवनस्य आश्रयता संबंधेन अन्वयः कर्तुं शक्यते। एवञ्च अर्थः भवति भवनाश्रया विक्लित्तिजनक व्यापारजनिका वर्तमान कालिकी कृतिः एवं साधुबोधः तन्मतेपि भवितुमर्हति। किन्तु यत्र एकं वाक्यम् अन्यदपि भाष्यकृता दत्तमस्ति, त्वं पचसि भवति, अत्र नैयायिकानां गतिर्नास्ति। कुतः? अत्र प्रथमान्तं पदं वर्तते। यदि प्रथमान्तार्थे भवति भवनक्रियायाः अन्वयः क्रियते, तदा भवनक्रियायापि कर्तृत्वं युष्मदर्थे गतं। युष्मदर्थः यदा कर्ता भवति तदा भवति इति प्रयोगः एव न स्यात्, त्वं पचसि भवसि इति तन्मते प्रयोगः स्यात्। एतावता भवद्भिः नैयायिकैः अस्माभिः वैयाकरणैः ईदृशे स्थले धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः अंगीकार्यः। त्वं पचसि भवसि वैयाकरणानां मते शाब्दबोधः सूत्राम् उपपद्यते। कुतः? त्वं पचसि इति वाक्यात् बोधः भवति युष्मदर्थाभिन्नः एकत्व विशिष्टः यः कर्ता तद्वृत्तिः विक्लित्तिजनकः वर्तमानकालिकः व्यापारः। स व्यापारः इदानीं कर्तृत्वेन भवनक्रियायां गच्छति। अतः त्वत्कर्तृक विक्लित्तिजनक वर्तमानकालिक व्यापार कर्तृकं भवनमिति बोधः। तदा व्यापारः कर्ता, व्यापारस्तावत् युष्मदर्थः नास्ति, पाकक्रिया युष्मच्छब्दवाच्या नास्ति इति कृत्वा तत्र प्रथमः एव भवति, प्रथम पुरुषः। यद्यपि प्रथम पुरुषः इति संज्ञा तु व्याकरणे नास्ति, तत्र प्रथम पुरुषः इति लोके उच्यते। बहव्यः तत्र भ्रान्तयः सन्ति, प्रथम पुरुषः मध्यम पुरुषः इति व्याकरणस्य संज्ञा नास्ति। एवमेव कर्तृवाच्यं कर्मवाच्यं इत्यादीनां प्रयोगकरणे शब्दानां प्रयोगकरणे क्लेशः वर्तते। अतः भवता सर्वैः संस्कृतज्ञैः कर्मवाच्यं कर्तृवाच्यं हिंदी भाषा तत्र वासनया तथा उच्यते। अत्र कर्मणि लकारः, कर्तरि लकारः, भावे लकारः इत्यादीनि वाक्यानि प्रयोक्तव्यानि सन्ति, न तु कर्तृवाच्यं कर्मवाच्यम् इत्यादि। अतः पचति भवति इत्यस्य साधुता तथा एव भवति, अन्यथा न भवति। एकः अत्र समयः यद्यपि अल्पः वर्तते, किन्तु वैयाकरणानां कृते नैयायिकानां कृते एकः विषयः नायं नूतनः उद्योते प्रदीपे च अयं विषयः प्रतिपादितः वर्तते। सर्वत्र चैत्रः पचति इत्यत्र चैत्रपदार्थस्य क्रियायाम् अस्माभिः वृत्तित्वसम्बन्धेन अन्वयः क्रियते। यतः चैत्रपदार्थे विक्लित्यनुकूल व्यापारः समवायेन उत्पद्यते। समवायेन क्रियावती तिष्ठति इति कृत्वा वृत्तित्वसम्बन्धेन कर्तुः क्रियायाम् अन्वयः सर्वत्र अस्माभिः प्रतिपाद्यते। किन्तु कैयटः वदति, भो पचति भवति इत्यत्र का गतिः? पश्यतु, अत्र कर्ता न किमपि द्रव्यपदार्थः, कश्चन द्रव्यपदार्थः चैत्रमैत्रादि, अपि तु स्वं व्यापारः एव कर्ता। तस्मिन् व्यापारे कथं व्यापारः तिष्ठेत्? मन्मते यदि सत्ता मात्रमुच्यते तदा तु सत्ता तत्र कर्मणि अपि भवति, चिन्ता नास्ति। किन्तु सत्तानुकूलः व्यापारः इति उच्यते, कथं तत्र समवायसम्बन्धः? अतः ईदृशे स्थले तेषाम् अभिप्रायः भाति तत्र कर्तुः क्रियायां समवायसम्बन्धः वैयाकरणानां नये अत्र तादृशः पचति भवति इति वाक्यस्य साधुता भवति। अतः वैयाकरणमतं ज्यायः भाति। इदानीम् अन्ते इदमेव अहं वच्मि, अयं विवादः तु वर्तते वैयाकरणानां मूलग्रन्थाः अस्माभिः अवश्यम् अवलोकनीयाः भवन्ति। तत्र शाब्दबोधप्रक्रियायां यत्र यत्र क्वचित् अस्माभिः प्रक्रिया प्रकाश्यते, मन्ये सा अपूर्णा वर्तते। अत्र महान् प्रयासः अपेक्षितः।
अत्र अस्य कृते सर्वत्रैव विश्वविद्यालयेषु कश्चन विभागः भवेत्, यस्य अध्यापकस्य इदमेव कार्यं भवेत्, वाक्यानि तानि संगृह्य तेषां कथं शाब्दबोधवर्णनम्। अहम् इच्छामि भवन्तः सर्वेपि अत्र पटले वाक्यानि वदन्तु, तस्य शाब्दबोधं कृत्वा वयं प्रेषयामः। वयं वा अन्ये जेपि सन्ति विद्वांसः ते करिष्यन्ति, किन्तु शाब्दबोधप्रक्रिया अत्यन्तं महती गभीरा च वर्तते। अस्तु, अद्य अत्रैव अहं विरमामि। धन्यवादः।